सर्वेभ्यो नमस्कारः। अस्य पाठस्य आरम्भं कुर्मः। मङ्गलश्लोकं वदामि आदौ। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ओम शांति शांति शांतिः। अयमस्माकं त्रयोविंशतितमः पाठः अस्ति। वयं सम्प्रति परिचयपाठ्यक्रमस्य अध्ययनं कुर्मः। तत्र पुनः द्वितीयः पाठः। तत्र परह्यः वयं सुभाषितद्वयं पठितवन्तः। तदनन्तरं पदसङ्ग्रहः इति भागम् अपि वयं दृष्टवन्तः। तत्र 6 नूतनाः धातवः आसन्। तेषां रूपाणि प्रत्ययान्तानि रूपाणि तिङन्तानि रूपाणि च दृष्टानि। वाक्यरचनार्थं केवलं तिङन्तरूपाणि प्रयुक्तानि अस्माभिः। अद्य तत्र पदसङ्ग्रहे विद्यमानानि यानि कृदन्तानि रूपाणि सन्ति पुनश्च तिङन्तानि रूपाणि सन्ति कर्मणि प्रयोगं कृत्वा वाक्यरचनां कुर्मः। तदनन्तरं पाठ्यक्रमे अग्रिमं भागं पश्यामः। तर्हि अभ्यासकार्यं तु अहं प्रतिभा भगिन्याः राधिका भगिन्याः च दृष्टवान्। वाक्यरचनायां भवतां सर्वेषां कुशलता क्रमेण वर्धमाना अस्ति। अतः मम अतीव आनन्दः तत्र यत् भवन्तः नित्यं पाठम् आगत्य सम्यक् श्रुत्वा सम्यक् अध्ययनं कृत्वा पुनश्च अभ्यासमपि कुर्वन्ति। तत्र यत् कुशलवर्धनं जायमानं वर्तते तत् च भवतां च अभ्यासकार्ये सम्यक् दृश्यते एव। अतः अभ्यासः तु कदापि न त्यक्तव्यः। श्रद्धया निष्ठया च यः अभ्यासः दीयते सः अभ्यासः कर्तव्यः। अभ्यासेन एव अस्माकं फलसिद्धिः भवति। अस्तु, एतावदुक्त्वा प्रकृतम् अनुसरामः। ततः पूर्वं कश्चन प्रश्नः अस्ति चेत् गृहकार्यतः इत्युक्ते अभ्यासकार्यतः वा गतपाठस्य विषये वा प्रश्नः अस्ति चेत् तद्भवन्तः अधुना प्रष्टुम् अर्हन्ति। अस्तु, तर्हि पाठस्य अनुवर्तनं कुर्मः। मम फलकं दृश्यते इति अहं भावयामि। आदौ अहं कांश्चन प्रश्नान् पृच्छामि। तेषाम् उत्तरं भवन्तः यच्छन्तु। तदनन्तरम् अभ्यासस्य अनुवर्तनं कुर्मः। द्वितीयः पाठः, परिचयग्रन्थे द्वितीयः पाठः। तत्र पुनः सुभाषितम् इति पञ्चमः भागः अस्ति। तर्हि सुभाषितम् आश्रित्य अहं लघु लघु प्रश्नान् पृच्छामि। तस्य उत्तरं दातुं प्रयत्नं कुर्वन्तु। कः दण्डं गृहीत्वा याति? वृद्धः। वृद्धः। पूर्णवाक्य उत्तरं वदन्तु। वृद्धः दण्डं गृहीत्वा याति। एवं कुर्मः। अनेन क्रमेण उत्तराणि वदन्तु। प्रतिभा भगिनी
शरत् महोदयः राधिका भगिनी एवं क्रमः भवतु अधुना आरभ्य अनेन क्रमेण उत्तराणि वदन्तु तर्हि आदौ प्रतिभा भगिनी कीदृशम् अङ्गं गलितम् अङ्गं गलितम् अङ्गं साधु वृद्धः किं न मुञ्चति वृद्धः इदानीं आशाखण्डं शरत् महोदयस्य एवं क्रमेण कुर्मः द्वितीयं प्रश्नं शरत् महोदयः द्वितीयप्रश्नस्य उत्तरं शरत् महोदयः वदेत् एवं तृतीयस्य राधिका भगिनी चतुर्थस्य पुनः प्रतिभा भगिनी अनेन क्रमेण भवतु वृद्धः धनेन नैव भवान् किं पश्यति द्वितीयपाठे सुभाषितं पश्यतु वृद्धः किं न मुञ्चति उत्तरं न जानाति चेत् वृद्धः धनेन न मुञ्चति भवान् न पठितवान् चिन्ता नास्ति राधिका भगिनी वृद्धः किं न मुञ्चति आशापिण्डं न मुञ्चति वृद्धः आशापिण्डं न मुञ्चति वृद्धस्य तुण्डं कीदृशम् अभवत् वृद्धस्य तुण्डं कीदृशम् अभवत् दशनविहीनं प्रतिभा भगिन्याः अवसरः भगिनी भवती नास्ति वा श्रूयते वा अत्रैव अस्मि कोऽपि आगतः अतः अस्तु चिन्ता नास्ति अधुना पुनः पृच्छामि वृद्धस्य तुण्डं कीदृशम् अभवत् वृद्धस्य तुण्डं दशनविहीनम् अभवत् साधु पुनः प्राज्ञः परार्थे किं किम् उत्सृजति अहमेव वदामि नैव क्रमशः पर्यायशः भवत्याः अवकाशः समाप्तः अधुना शरत् महोदयस्य सः न जानाति चेत् राधिका भगिनी प्राज्ञः किं किं परार्थे उत्सृजति राधिका भगिनी प्राज्ञः धनानि जीवितं च एव परार्थे उत्सृजेत् अहम् उत्सृजति इति पृष्टवान् तर्हि उत्तरमपि तथैव भवतु प्राज्ञः किं किं परार्थे उत्सृजति प्राज्ञः धनानि जीवितं चैव परार्थे उत्सृजति यदि प्रश्ने उत्सृजेत् इति अस्ति तर्हि उत्तरे अपि उत्सृजेत् किन्तु प्रश्ने उत्सृजति इति लट् लकारस्य प्रयोगः तर्हि उत्तरे अपि समानलकारस्य प्रयोगः भवतु प्रतिभा भगिनी प्राज्ञः कदा धनानि जीवितं चैव परार्थे उत्सृजेत् कदा इति तत्र प्रश्नवाचकशब्दः प्राज्ञः कदा धनानि जीवितं चैव परार्थे उत्सृजेत् यदा विनाशे नियते सति तदा विनाशे नियते सति सन्निमित्ते प्राज्ञः धनानि जीवितं चैव उत्सृजेत् सम्यक् तत्र सतिसप्तमी प्रयोगः क्रियते चेत् यदि इति पदस्य आवश्यकता नास्ति यदि शब्दस्य प्रयोगः क्रियते चेत् तदा तर्हि
सति सप्तमी प्रयोगः न कर्तव्यः। अस्तु स्पष्टं किल? यदि यदि शब्दस्य प्रयोगः भवति तर्हि सति सप्तमी प्रयोगः मास्तु। सति सप्तमी प्रयोगः भवति चेत् यदि शब्दस्य प्रयोगः मास्तु। किन्तु भवत्याः उत्तरं तु सम्यक् अस्ति। अग्रे गच्छामः अधुना। अहं केवलं अस्तु इदानीं नी धातुः तुमुन् प्रत्ययः किं रूपं सिद्ध्यति? शरत् महोदयः, नी धातुः तुमुन् प्रत्ययः राधिका भगिनी? नेतुं। नेतुं, सम्यक्। कीदृशं पदम् अस्ति नेतुं? तुमन् प्रत्यय। तुमुन् प्रत्ययान्त शब्दः, सम्यक्। किन्तु नेतुम् इति कीदृशं पदमस्ति? नामपदं वा क्रियापदं वा नो चेत् नामपदम् इव? कृदन्तं कृदन्तपदम् इति सत्यं, किन्तु नामपदं वा क्रियापदं वा अव्ययं वा? अव्ययः। कृदन्तದಲ್ಲಿ नामपदार्थदಲ್ಲ महोदय? इदानीं कृत् प्रत्ययस्य योजनेन कदाचित् नामपदं भवति, कदाचित् अव्ययं भवति। नेतुम् इति अव्ययम्। नेतुम् इति पदस्य विभक्तिरूपाणि सन्ति वा? न महोदय, न सन्ति। तर्हि अव्ययम्। अव्ययं च, यथा, इति, एतानि अव्ययानि। अव्ययम् अस्ति चेत् तस्य विभक्त्यन्तानि रूपाणि भिन्न भिन्न रूपाणि न भवन्ति। अतः नेतुं कीदृशं पदं? नेतुं कृदन्तम् अस्ति, अव्ययम् अस्ति। साधु। दृश् धातुः क्त्वा प्रत्ययः। प्रतिभा भगिनी। दृष्ट्वा। दृष्ट्वा कीदृशं पदं? त्वान्त कृदन्त शब्दः अव्ययम्। कृदन्तशब्दः अथवा कृदन्तपदं पुनश्च अव्ययं। निन्द् निन्द् त्वा प्रत्ययः किं रूपं भवति? निन्द् धातुः त्वा प्रत्ययः। यः जानाति सः उत्तरं वदतु। निन्द् त्वा। निन्दित्वा। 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 हर् धातुः लृट् लकारः हरिष्यति। हरिष्यति। नी धातुः लृट् लकारः नेष्यति। नेष्यति। दृश् धातुः लृट् लकारः द्रक्ष्यति। द्रक्ष्यति। साधु। इदानीम् अन्येषां रूपाणाम् अभ्यासं कुर्मः। लट् इत्यस्य अभ्यासः अभवत्। लृट् पुनश्च तवतु तुमुन् अशत्रु एतेषाम् अभ्यासः अभवत्। त्वा प्रत्ययस्य अभ्यासम् अहं विशेषतया न करोमि, तत्तु सुलभमेव अस्ति। तर्हि अधुना तव्यत् अनियर्, तव्यत् पुनः अनियर् इत्यस्य रूपस्य अभ्यासं कुर्मः। तर्हि तत्र आदौ काद् धातुः तव्यत् तव्यत् अस्ति चेत् तत्र किं रूपं भवति? किं रूपं भवति राधिका भगिनी? काद् धातुः तव्यत् आदितव्यः पुल्लिङ्गम्।
खादितव्या स्त्रीलिङ्गं खादितव्यं नपुंसकलिङ्गम् एवम् अन्येषां धातूनामपि वदतु क्रमेण हर् निन्द् नी क्रीड् दृश् सम्यक् न शृणोमि महोदय मम ध्वनिः सम्यक् नास्ति वा मित्राणि न श्रूयते महोदय पुनरेकवारं परिशीलनं करोमि सम्पर्कः तु दृढः एव अस्ति अधुना श्रूयते वा राधिका भगिनी हरि ओम् शृणोमि महोदय सम्यक् तर्हि तव्यत् हर् किं भवति हर्तव्यः हर्तव्या हर्तव्यं सम्यक् निन्द् निन्दितव्यः निन्दितव्या निन्दितव्यं नेतव्यम् अल्ल सम्यक् नेतव्यः नेतव्या नेतव्यं क्रीड् क्रीडितव्यः क्रीडितव्या क्रीडितव्यं दृश् द्रष्टव्यं द्रष्टव्यः द्रष्टव्या द्रष्टव्यं सम्यक् द्रष्टव्यं द्रष्टव्यः द्रष्टव्या इदानीम् अत्र कर्मणि अस्ति तव्यत् प्रत्ययः सर्वदा प्रत्ययः कर्मणि प्रयुज्यते कर्मणि कर्मणि इदानीं विचिन्त्य वाक्यानि वदति वा आदौ खाद् धातोः बालेन अन्नः अन्नं खादितव्यं सम्यक् हर् महोदय अन्नं पुल्लिङ्गं स्त्री नपुंसकलिङ्गम् अन्नः पुल्लिङ्गं पदम् अन्नशब्दस्य लिङ्गं पृच्छति वा अन्नम् इति नपुंसकलिङ्गमेव अन्नम् अन्नः नास्तु नैव इदानीम् अत्र पश्यतु अर्थद्वयम् अस्ति अन्नं नाम सिद्धान्नम् इत्युक्ते कुक्ड रैस् तस्मिन् अर्थे नपुंसकलिङ्गम् अस्ति अन्नं कुक्ड रैस् इत्यस्मिन् अर्थे नपुंसकलिङ्गम् अस्ति अत्र विशेषणम् इत्यपि लिखितम् अस्ति अन्न अत्र कः अर्थः इत्युक्ते ईटबल एडिबल एडिबल इत्यस्मिन् अर्थे तिन्नुव पदार्थ इत्यस्मिन् अर्थे विशेषणम् अस्ति अन्नः अन्ना अन्नम् इति त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति विशेषणपदं यदा तिन्नुव पदार्थ इति अर्थः अस्ति यदा साक्षात् वैट् रैस् इति न अन्नम् इत्युक्ते कुक्ड रैस् तदा तु केवलं नपुंसकलिङ्गम् स्पष्टं वा अत्र कः भेदः इति कन्नडकोशे अपि एकवारं अवलोकनं कुर्मः अत्र किमपि मास्तु अत्र अपरः अर्थाः अपि दत्ताः तेन अस्माकं भ्रमः भवति अधुना मास्तु हर् अन्नः इति वाक्ये कथम् उपयुक्तम् इदानीं रोटिका अस्ति रोटिका अत्र खाद्यपदार्थः अस्ति अस्य कृते अन्ना इति विशेषणं भवति रसः इति अस्ति फलरसः तत्र अन्नः इति भवति पुनः मधुरम् इति अस्ति तस्य कृते अन्नम् इति भवति इदानीं वाक्ये वयं वदामः मम गृहे अनेकानि खाद्यानि सन्ति खाद्यानि नाम खाद्यपदार्थाः सन्ति मम गृहे अनेकानि अन्नानि सन्ति
यथा खाद्यानि तथा अन्नानि। अत्र किम् उच्यते? अत्र अन्नानि नाम कुक्ड राइस इति न, ईटेबल्स इति अर्थः। अत्रापि ईटेबल्स इति अर्थः। अस्तु महोदय। तर्हि द्वितीयं वाक्यं राधिका भगिनी। हर् बालेन अल अर्चकेन पुष्पं हर्तव्यम्। पुष्पं हर्तव्यम्। इदानीं ಹರಣಂ ನಾಮ ತಗೊಳ್ಳೋದು ಅಂತ ಅರ್ಥ ಅಲ್ಲ. ಕನ್ನಡದಲ್ಲಿ ಏನ್ ಕೊಟ್ಟಿದ್ದಾರೆ ಅರ್ಥ ಅಲ್ಲಿ? ಒಯ್ಯು. ಒಯ್ಯುವುದು ಅಂದ್ರೆ ಕೊಂಡೋಗುದು. ಹೌದಾ? ಅಪಹರಣಂ ತು ತತ್ರ ಕಿಡ್ನಾಪ್ ಇತಿ ಭವತಿ. ಇವಾಗ ಐ ವಾಂಟ್ ಯು ಟು ನೋ ದ ಡಿಫರೆನ್ಸ್ ಬಿಟ್ವೀನ್ ಹರಣಂ ಅಂಡ್ ನಯನಂ. ಪುಸ್ತಕ ತಗೊಂಡು ಸ್ಕೂಲ್ಗೆ ಹೋಗೋದು ಹರತಿ ಅಂತ ಹೇಳಕ್ಕಾಗಲ್ಲ, ನಯತಿ ಅಂತ ಹೇಳ್ಬೋದು. ಬಾಲಃ ನಯತಿ ಮುನ್ನಡೆಸು ಕರೆದೊಯ್ಯು ಅರ್ಥ ಕನ್ನಡದಲ್ಲಿ. ಕನ್ನಡದಲ್ಲಿ ನೀ ಧಾತುವಿಗೆ ಮುನ್ನಡೆಸು ಕರೆದೊಯ್ಯು. ಅತ್ರ ಅರ್ಥದ್ವಯಂ ಅಸ್ತಿ. नी धातुः एकः अर्थः अस्ति यत् कार्यं नायकः करोति. नायकस्य किं कार्यं भवति? सः जनान् नयति. जनान् नयति नाम अग्रे किं कार्यं कर्तव्यं, अस्माकं लक्ष्यं किं भवतु, यद्यत् कार्यं नायकः करोति तदेव नयति इति उच्यते. he leads the team इति अर्थः. लीडर नायकः leads, तदेव नयति इत्यस्य अर्थः. अपरः अर्थः अस्ति नी धातोः प्रापणम् इति. इत्युक्ते इतः वस्तु स्वीकृत्य अपरत्र प्रापयति. बालकः पुस्तकं विद्यालयं नयति. पूर्वं पुस्तकं गृहे आसीत्, किन्तु अनन्तरं पुस्तकं विद्यालये भवति. एवं नयति टु टेक् इति अर्थः, तगोण्डोगुवुदु. किन्तु हरणं हरति इत्यस्य कन्नड भाषया कथं वक्तव्यं? टु रिमूव् इति भवन्तः चिन्तयन्तु. टु रिमूव् and take, to remove and take ಅಂತ ಅರ್ಥः. चोरः हरति, अर्चकः न हरति. स्टील इति भवति खलु महोदय? कन्नडದಲ್ಲಿ ಹೇಳಿ ಮहोदय. चोरः हरति अथवा इदानीं मनोहरः हरति. इदानीं मनोहरः इति एकं पदम् अस्ति. यदि किमपि अतीव सम्यक् अस्ति, अतीव सुन्दरम् अस्ति, तर्हि वयं किं वदामः? मनोहरम् अस्ति. इत्युक्ते अस्माकं मनः हरति. अस्माकं मनः हरति इति तत्र एकः अर्थः अस्ति. क्लेशहरः, क्लेशहरः इति एकं पदम् अस्ति परमात्मनः कृते. क्लेशहरः क्लेशान् हरति, क्लेशान् हरति. अतः आङ्ग्लग्रन्थे केवलं टु टेक् इति नास्ति, टु टेक् अवे इति लिखितम् अस्ति. प्रायः अत्र टु रिमूव् इति अस्य तात्पर्यम् अस्ति. क्लेशहरः भगवान् भक्तजनानां क्लेशहरः अस्ति. तत्र क्लेशनयः इति न भवति, क्लेशहरः क्लेशान् हरति इति. क्लेशहरः प्रहरति प्रहरति नाम प्रहरति इस् ईक्वल् टु ताडयति. ओके, अत्र उपसर्गः न योजनीयः, मूलधातोः एव अर्थः चिन्त्यते. प्रहरः नाम प्रहरति नाम ताडयति इति अर्थः. अतः
हरति हरति इत्यस्य टु रिमूव् टु टेक् अवे तगोण्ड् होग्बिडोदु इति अर्थः भवती किमपि वदति राधिका भगिनी किं वदति सम्यक् न जानामि महोदय हरति अस्तु पुनः अग्रे चर्चा भविष्यति तदा स्पष्टता स्यात् इदानीम् अहं वदामि चोरेण धनं हर्तव्यम् चोरेण धनं हर्तव्यं वाक्यं शुद्धमस्ति अत्र इदानीम् अग्रे निन्द् स्वामिना सेवकः निन्दितव्यः सम्यक् अग्रे माता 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 बालकेन निन्दितः नैव नैव कर्मणि बालकेन माता माता इति स्त्रीलिङ्गे अस्ति बालकेन माता निन्दितव्या अत्र तव्यत् प्रत्ययः तप् प्रत्ययः नास्ति तव्यत् प्रत्ययः निन्दितव्या बालकेन माता निन्दितव्यः निन्दितव्या स्त्रीलिङ्गं माता प्रथमा विभक्ति निन्दितव्या निन्दितव्या राधिका भगिनी क्रीड क्रीड बालेन क्रीड भगिनी सर्वदा तत्र प्रथमा विभक्ति पदं भवतु इति नास्ति बालेन क्रीडितव्यम् बालेन कन्दुकं क्रीडितव्यं सम्यक् महोदय बालेन कन्दुकेन क्रीडितव्यम् इति भवति बालेन कन्दुकेन क्रीडितव्यम् अथवा बालेन प्रातः क्रीडितव्यं बालेन सम्यक् क्रीडितव्यम् कन्दुकेन बालकः क्रीडितवान् महोदय अधुना तव्यत् प्रत्ययस्य अभ्यासः अतः केवलं कर्मणि एव वाक्यानि वक्तव्यानि अधुना गतपाठे कर्तरि प्रयोगस्य अभ्यासः कृतः अधुना केवलं कर्मणि प्रयोगे तव्यत् प्रत्ययस्य अहम् अवकाशं ददामि क्रमशः अधुना राधिका भगिनी वदतु तदनन्तरं प्रतिभा भगिनी तदनन्तरं भवतः अवकाशः तेषां वाक्यानि सम्यक् शृणोतु ते कर्तरि वदन्ति वा कर्मणि वदन्ति वा इति तदा भवतः अपि अभ्यासः भवति राधिका भगिनी स्पष्टं वा सर्वदा तत्र कर्मपदं भवतु इति नास्ति बालेन क्रीडितव्यम् इत्युक्ते मक्ळु आडबेकु मगु आडबेकु इत्येव अर्थः तत्र पुनः बालेन कन्दुकं क्रीडितव्यम् इति नास्ति यतोहि क्रीड् धातुः अकर्मकः इत्युक्ते तस्य कर्मपदं न भवति अतः कन्दुकेन साधनं साधनार्थे तृतीया विभक्तिः बालकेन कन्दुकेन क्रीडितव्यम् आग भावे प्रयोग आगुदिल्वा कर्मपद नास्ति भावे प्रयोग सत्यं सत्यं भावे प्रयोगः एव भवति अकर्मकः धातुः अस्ति चेत् भावे प्रयोगः तर्हि क्रीड् धातोः भावे प्रयोगः एव शक्यते बालकेन क्रीडितव्यं कर्मपदं न भवति सत्यम् अन्तिमं दृश्य बालेन चित्रं दर्शनीयम् तव्यत् अनियर् प्रत्ययः न द्रष्टव्यम् द्रष्टव्यं सम्यक् अधुना प्रतिभा भगिनी अनियर् प्रत्ययस्य रूपाणि वदतु वाक्यानां रचनां करोतु अनियर् खादनीयं हरणीयं निन्दनीयं दनीयं नेयं नयनीयं नयनीयम् इति भवति नयनीयम् क्रीड्
क्रीडनीयं दर्शनीयं सम्यक् वाक्यरचनां करोतु फलानि खादनीयानि फलानि खादनीयानि सम्यक् भगवता मम चित्तः हरणीयः चित्तपदस्य लिङ्गं नपुंसकलिङ्गं तर्हि वाक्यं किं भवति भगवता मम चित्तं हरणीयं सम्यक् कुकर्म सदा निन्दनीयं सम्यक् कुकर्म सदा निन्दनीयम् सूक्तिः सर्वदा नयनीयं पुनः परिशीलयतु वाक्यम् गुरुवाक्यानि सदा नयनीयानि वाक्यं शुद्धं व्याकरणदृष्ट्या वाक्यं शुद्धं गुरुवाक्यानि सर्वदा नयनीयानि किन्तु वाक्यस्य कः अर्थः ಗುರುವಾಕ್ಯಗಳನ್ನ ಯಾವಾಗಲೂ ಮನಸ್ಸಿನಲ್ಲಿ तर्हि पालनीयानि इति धातुः भवति नयनीयानि इति न भवति अथवा गुरुवाक्यानि अग्रे नयनीयानि इति भवति महोदय गुरुवाक्येन न महोदय भगिनी किं वदति गुरुवाक्यानि इति भगिनी बहुवचने वदति गुरुवाक्यानि गुरुवाक्यं गुरुवाक्ये गुरुवाक्यानि गुरोः वाक्यानि अग्रे नयनीयानि इत्यस्य कः अर्थः महोदय ಈ ವಾಕ್ಯದಲ್ಲಿ ಕರ್ತೃಪದ किं नास्ति प्रायः अत्र अध्याहारः कर्तव्यः सर्वैः अथवा भक्तैः किमपि अत्र कर्तृपदं योजनीयम् सर्वैः भक्तैः इति सत्यनिष्ठैः सत्यव्रतैः यत्किमपि तत्र अग्रे नयनीयानि गुरुवाक्यानि अग्रे नयनीयानि इत्युक्ते अस्य वाक्यस्य कः अर्थः इत्युक्ते यदा गुरुः आसीत् अथवा यत्र गुरुः अस्ति सः वदति साक्षात् केचन जनाः तस्य वाक्यानि शृण्वन्ति किन्तु तावता न अलम् अग्रे अपि गुरुवाक्यानि नयनीयानि तर्हि अस्माकं सन्ततिः अपि गुरुवाक्यानि अस्माकं सन्ततिः अपि गुरुवाक्यानि शृणुयात् अनुसरेत् अथवा अस्तु गुरुणा वाक्यम् उक्तं तस्य परिपालनमपि कर्तव्यं किल तस्य पालनं तस्य आचरणमपि कर्तव्यं किल तस्मिन् अर्थे अग्रे नयनीयानि इति अर्थः अस्ति अस्तु क्रीड बालिकाभिः क्रीडनीयानि बालिकाभिः
क्रीडनीयानि क्रीडनीयानि अत्र भवती किमर्थं बहुवचनस्य प्रयोगं कृतवती? अत्र कर्मपदं प्रथमा विभक्त्यन्तं पदं किमपि नास्ति। यदि अत्र प्रथमा विभक्त्यन्तं पदं बहुवचने अस्ति तर्हि अत्र क्रीडनीयानि, किन्तु नास्ति किमपि। यदि किमपि नास्ति तर्हि अस्माभिः एकवचनस्य प्रयोगः एव कर्तव्यः। बालिकाभिः क्रीडनीयम् इत्येव भवति। अस्तु। यदा वयम् अभ्यासं कुर्मः तदा एव एतादृशाः सन्दर्भाः बहिरागच्छन्ति, नो चेत् गुप्ततया तिष्ठन्ति। तदा एव वयमपि अधिकं ज्ञातुं प्रभवामः। क्रीडनीयम् इत्येव भवति। अन्तिमं दृश्। यात्रास्थलानि दर्शनीयानि। यात्रास्थलानि दर्शनीयानि। राधिका भगिनी प्रतिभा भगिनी किं करोति इत्युक्ते प्रतिभा भगिनी कर्तृपदं न वदति। दोषः नास्ति, तत्र वाक्यं शुद्धमेव। पुनः तत्र कर्तृपदं योजनीयं चेत् इदानीं प्रश्नः भवति, केन यात्रास्थलानि दर्शनीयानि इति। तस्य उत्तरं पुनः चिन्तनीयं भवति। अस्तु, छात्रैः वा, युवकैः वा, भारतीयैः वा, यत्किमपि, मया वा। ಮಹೋದಯ ಕರ್ಮಪದ ಇಲ್ಲದಿದ್ರೆ ಅಲ್ಲಿ ಪುಲ್ಲಿಂಗವನ್ನೇ ಹಾಕ್ಬೇಕಾ, ನಪುಂಸಕಲಿಂಗವನ್ನೇ ಹಾಕ್ಬೇಕಾ? ನಪುಂಸಕಲಿಂಗಂ ಏಕವಚನಂ। कर्मपदं नास्ति चेत्, यथा क्रीड इत्यस्य कर्मणि प्रयोगे इत्युक्ते भावे प्रयोगे नपुंसकलिङ्गम् एकवचनम् एव प्रयोक्तव्यम्। दर्शनीयम् इति भवति वा महोदय? तर्हि दर्शनीयं दृश् धातुः सकर्मकः अस्ति। कर्मपदम् अपेक्षते। अहं पश्यामि, प्रश्नः भवति, किं पश्यामि, किं पश्यति? अहं चित्रं पश्यामि, अहं पुस्तकं पश्यामि, अहं वृक्षं पश्यामि। अतः कर्मपदम् अपेक्षितं भवति दृश् धातोः। तर्हि कर्मणि अपि तत्र प्रथमा विभक्त्यन्तं पदं भवति। मया ग्रन्थः दर्शनीयः, तेन सूर्यः दर्शनीयः। किन्तु क्रीड् इति धातुः अकर्मकः अस्ति। अकर्मकः नाम यः धातुः कर्मपदं न अपेक्षते, सः क्रीडति। सः किं क्रीडति इति प्रश्नः न भवति। कन्दुकेन क्रीडति अथवा हस्तेन क्रीडति अथवा अन्यैः बालकैः सह क्रीडति इति वाक्यप्रयोगः भवति। सामान्यस्तरे अहं वदामि, अस्यापि अपवादाः सन्ति, किन्तु सामान्यस्तरे आदौ वयम् अवगच्छामः, तदनन्तरम् अपवादस्यापि ज्ञानं भविष्यति। राधिका भगिनी, कः प्रश्नः? राधिका भगिनी, किमपि प्रष्टव्यं वा त्वया? न महोदय। अस्तु, अधुना शरत् महोदयस्य अवकाशः। किं रूपं वक्तव्यम् इति आदौ अत्र लिखामि। लट् किन्तु कर्मणि। ग्रन्थे एव अस्ति शरत् महोदयः, चिन्तयित्वा वक्तव्यम् इति नास्ति। ग्रन्थे तत्र पदसङ्ग्रहः, परिचयपाठस्य पदसङ्ग्रहः आङ्ग्लग्रन्थे 32। तत्र धातवः सन्ति, तत्र द्वितीयं रूपं यद् लिखितमस्ति तदेव कर्मणि लट्। तर्हि खाद् इत्यस्य किं रूपं? खादित। ग्रन्थः अस्ति वा? खादति। तव पार्श्वे ग्रन्थः अस्ति वा? आम्। ग्रन्थं दृष्ट्वा वदतु तर्हि। द्वितीयं तत्र किं लिखितमस्ति? पदसङ्ग्रह खाद्। कन्नड द्वितीयं
द्वितीयं नाम खाद् इत्यस्य अधः बहूनि रूपाणि लिखितानि सन्ति, तत्र द्वितीयं रूपं किं लिखितम् अस्ति खादितव्यम् महोदय? कन्नडग्रन्थे खाद्यते द्वितीयं रूपं किम् अस्ति? खाद्यते खाद्यते। एवं हर् धातोः रूपं किं भवति? ह्रियते ह्रियते। ह्रियते ह्रियते। निन्द् निन्धातु निन्धते निन्द्यते क्षम्यतां निन्ध्यते निन्द्यते। नी धातोः नीयते क्रीड् धातोः क्रीड्यते दृष् धातोः दृश्यते कर्मणि प्रयोगे वाक्यरचनां कर्तुं जानाति वा? अभ्यासः कृतः वा? न महोदय तर्हि चिन्ता प्रयत्नं नास्ति। करोमि। मास्तु, अधुना समयस्य व्ययः भवति। भवान् पूर्वं पाठार्थं न आगतवान् इत्यतः अभ्यासः न अभवत्। अधुना रूपस्य ज्ञानं भवतु। खाद्यते, ह्रियते, निन्द्यते, नीयते, क्रीड्यते, दृश्यते। पुनरेकवारम् एतानि रूपाणि पठतु। खाद्यते ह्रियते निन्द्यते नीयते क्रीड्यते दृश्यते पीयते। पीयते। तत्र कन्नडग्रन्थे पाधातुः अपि अस्ति। मम ग्रन्थे दृश् एव अत्र अन्तिमः धातुः, अतः अहं दृश् पर्यन्तं लिखितवान्। अस्तु, इदानीं मित्राणि अग्रे गच्छामः। किमर्थम् अहम् अधुना वाक्यरचनां मा करोतु इति उक्तवान् इत्युक्ते, पुनः पुनः मया पठितस्य एव पाठनं कर्तव्यं भवति। मया पूर्वं पाठितं, तत्र अभ्यासः न क्रियते चेत् संशयः, पुनः आदितः पाठनीयं। तदर्थम् अधिकः समयः। अनन्तरं भवान् लिखित्वा प्रेषयतु, तस्य परिशीलनं करोतु। इदानीम् अग्रे गच्छामः। आम् महोदय। काव्यकथा, काव्यकथा इति अस्ति। भवान् एव महोदय, पठतु। एकं संशयः अस्ति महोदय। एकः संशयः अस्ति। कः संशयः? खादितव्यं तव्यतनियर् कर्मनिरूपे रूपं कर्तरि प्रयोगे विधिलिङ्गार् इनि कृदन्त अस्ति वा? उत्तमः प्रश्नः। प्रतिभा भगिनी, भवती राधिका भगिन्याः प्रश्नम् अवगतवती वा? पुनः पृच्छतु राधिका भगिनी। अस्य उत्तरं प्रतिभा भगिनी एव वदति। भवती पृच्छतु प्रश्नं। संस्कृतेन पृच्छतु। न जानामि महोदय। प्रयत्नं कर्तव्यं, प्रयत्नः कर्तव्यः। न जानामि इति सर्वदा न वक्तव्यं। यावत् शक्यते तावत् वदतु। पूर्वं यथा भवती पृष्टवती तत् साधु एव, तथैव पृच्छतु। न महोदय, प्रयत्नः कर्तव्यः, न इति न वक्तव्यम्। कर्तरि प्रयोगे इनि कृदन्त अस्ति वा? तव्यतनियर् रूपम्। इदानीम् अहं प्रश्नं स्पष्टीकरोमि, उत्तरं प्रतिभा भगिनी भवती वदतु। कर्मणि प्रयोगे तव्यत् अथवा अनियर् प्रत्ययः भवति। तर्हि तस्यैव वाक्यस्य कर्तरि वक्तव्यं चेत् अत्र कः प्रत्ययः अथवा कः लकारः इति भगिन्याः प्रश्नः। लकार जानामि महोदय, विधिलिङ्ग। भगिनी वदति लकारं जानाति। तव्यत् अनियर् कर्मणि अस्ति चेत् कर्तरि तद् वाक्यं वक्तुं विधिलिङ्ग् लकारस्य प्रयोगः कर्तव्यः। सम्यक् अस्ति। किन्तु कश्चन प्रत्ययः अपि भवति वा? यतोहि अत्र प्रत्ययः अस्ति, लकारः नास्ति।
उत्तरं अಲ್ಲ महोदय विधिलिङ्ग कर्मण्यಲ್ಲೂ उंटಲ್ಲ इल्वा लकार नास्ति तदपि अस्ति इदानीम् अस्माकम् उद्देश्यं किं कर्मणितः कर्तरि अहम् एकवारं स्पष्टीकरोमि लघुवाक्यं स्वीकुर्मः बालेन ग्रन्थः दर्शनीयः बालेन ग्रन्थः दर्शनीयः इति अर्थः अस्ति मास्तु दर्शनीयः इति मास्तु तत्र बालेन ग्रन्थः नयनीयः इति लिखामि नयनीयः कुत्र नयनीयः इति न वदामि केवलं अस्य वाक्यस्य कर्तरि किं रूपं भवति प्रतिभा भगिनी बालः ग्रन्थं नयेत् बालः ग्रन्थं नयेत् इति विधिलिङ्ग् लकारः भवति विधिलिङ्ग् भवति राधिका भगिन्याः प्रश्नः अस्ति अत्र तु प्रत्ययः अस्ति अन्यत् प्रत्ययः किन्तु अत्र लकारः अस्ति कर्तरि वक्तुं प्रत्ययः अपि किमपि अस्ति वा इति प्रश्नः मम उत्तरम् अस्ति नास्ति लकाररूपेण एव वक्तव्यं लकारस्य प्रयोगं कृत्वा एव कर्तरि वाक्यं वक्तव्यम् अस्तु महोदय अवगतम् इदानीं राधिका भगिन्याः अपरः प्रश्नः अस्ति अतः विधिलिङ्ग् लकारः कर्तरि अस्ति किल अस्ति इदानीम् अस्य एव वाक्यस्य पुनः यदि कर्मणि वक्तव्यं बालः ग्रन्थः क्षम्यतां बालेन ग्रन्थः अधुना प्रत्ययस्य प्रयोगः मास्तु विधिलिङ्ग् लकारस्य कर्मणि किं रूपं भवति नम्येत महोदय नम्येत इदानीं तत्र ग्रन्थे किं रूपं लिखितम् अस्ति लट् लकार विधि लट् कर्मणि लट् किं रूपम् अस्ति नीयते नीयते किल नीयते नाम वन्दते तद्वत् अस्ति वन्दते वन्द् धातोः विधिलिङ्ग् लकारे किं रूपम् अस्ति वन्देत एवं यदि वन्दते नीयते तर्हि वन्देत अत्र नी धातोः किं भवति नीयेत तर्हि इदानीं वाक्यं पूरयामः बालेन ग्रन्थः नीयेत इत्येव रूपं भवति अधुना तर्हि कर्मणि लकारस्य प्रयोगेणापि सिद्ध्यति वाक्यम् अथवा प्रत्ययस्य प्रयोगेणापि वाक्यं सिद्ध्यति किन्तु सरलता कुत्र अस्ति प्रत्यये एव सरलता अस्ति अतः सामान्यतया बालेन ग्रन्थः नयनीयः इति प्रयोगं कुर्वन्ति नो चेत् अपरं क्रियापदमपि स्मर्तव्यम् नी धातोः कर्मणि विधिलिङ्ग् लकारः किं रूपम् इति चिन्तनीयं भवति यदि अभ्यासः नास्ति तर्हि क्लेशाय भवति अतः ಅಲ್ಲ ಮಹೋದಯ ಪ್ರತ್ಯಯ ಕಷ್ಟ ಮಹೋದಯ ಅದು ಪುಲ್ಲಿಂಗ ಸ್ತ್ರೀಲಿಂಗ ನೋಡ್ಬೇಕಲ್ಲ लिङ्गं स्त्रीलिङ्गं सम्यक् ನೋಡ್ಬೇಕು ಆಕಾರದಲ್ಲಿ ಯಾವುದು ಆಗ್ತದಲ್ಲ अस्तु भवतु भवत्याः कृते यदि क्रियापदस्य प्रयोगे सरलता अस्ति तर्हि भवती क्रियापदस्य प्रयोगमेव करोतु यत्र येषां सौकर्यं तत्र ते तदेव प्रयोक्तुम् अर्हन्ति सारल्यानुसारं मम कृते
प्रत्ययस्य प्रयोगे सरलता, भवत्याः कृते क्रियापदस्य प्रयोगे सरलता भवतु। तथैव संस्कृतभाषा विशाला अस्ति, सर्वेषां कृते सारल्यमार्गं दर्शयति एव, अतः चिन्ता नास्ति। अस्तु। इदानीं पाठं प्रति आगच्छामः। तर्हि अत्र रूपाणि ज्ञातानि, अयं विषयः अपि चर्चितः। इदानीं शरत् महोदय, तत्र ग्रन्थे अग्रे किम् अस्ति? काव्यकथा अस्ति, सिंहदिलीपयोः संवादः, तस्य पठनं करोतु महोदय। सर्वे अपि सम्यक् शृण्वन्तु। शृणोति वा? आम्, श्रूयते। काव्यकथा सिंहदिलीपयोः संवादः। नन्दिनी अन्यस्मिन् दिने नृपस्य परीक्षां कृतवती। सा हिमालयस्य गुहां प्रविष्टवती। दिलीपः पर्वतस्य सौन्दर्यं पश्यन् आसीत्। तदा एकः सिंहः नन्दिनीं बलात्कारेण गृहीतवान्। तेन पीडिता धेनुः उच्चैः क्रन्दनं कृतवती। नृपः आक्रन्दनं श्रुतवान्। धेनुम् अपश्यत्। धेनुं सिंहः आकर्षति। दिलीपः कुपितः अभवत्। सिंहस्य वधं कर्तुं निश्चयं कृतवान्। निशङ्गात् बाणं स्वीकर्तुं करं स्थापितवान्, किन्तु करः तत्र एव स्थगितः अभवत्। नृपस्य अपमाननं सञ्जातं। कोपः अपि अधिकः जातः। पर्याप्तं। तदा अत्र विरामं स्वीकुर्मः। पुनरेकवारं स्वतः एव सर्वे मनसि एकवारं सूक्ष्मतया पश्यन्तु, पठन्तु च। एतावन्तं भागं पुनरेकवारं सर्वे पश्यन्तु। अहं प्रश्नान् पृच्छामि। तत्पूर्वं भवतां मनसि कश्चन प्रश्नः अस्ति चेत्, कस्यचित् पदस्य अर्थः न ज्ञायते चेत् अधुना मां पृच्छन्तु। अत्र कथाभागः प्रथमपाठतः अनुवर्तनं भवति। प्रथमपाठे किञ्चित् भागः तत्र उक्तः, तस्यैव अनुवर्तनं द्वितीयपाठे अस्ति, काव्यकथा इति। महोदय, सञ्जातं प्राकृत्वे जायते इति धातुः अस्ति किल, जायते, जायेते, जायन्ते। सम् उपसर्गः, जा धातुः, तप् प्रत्ययः, नपुंसकलिङ्गम्। अत्र कः विचारः इति स्पष्टं वा? कथा वस्तु स्पष्टं भवेत्। अत्र निशङ्गात् बाणं स्वीकर्तुं करं स्थापितवान्, निशङ्गात् इति अस्ति। तर्हि निशङ्ग इति पदस्य कः अर्थः?
शरस्य आधारः तूणीरः इति उच्यते। इदानीं शरः नाम बाणः। पृष्ठतः तत्र यत्र बाणाः स्थापिताः भवन्ति तस्य पात्रविशेषस्य नाम अस्ति तूणीरः अथवा निषङ्गः अथवा शराधारः। आधारः शरस्य शराणाम् आधारः शराधारः तूणी। एतानि सर्वाणि अपि किं समानार्थकानि पदानि। तूणीरः निषङ्गः शराधारः इति स्मरन्तु। स्पष्टं वा? तस्मात् निषङ्गात् बाणं स्वीकर्तुं करं स्थापितवान्। इदानीं प्रश्नं करोमि अहं। नन्दिनी अन्यस्मिन् दिने नृपस्य परीक्षां कृतवती। कर्तरि अस्ति वा कर्मणि अस्ति वा? कर्तरि। कर्तरि महोदय। सा हिमालयस्य गुहां प्रविष्टवती। कर्तरि। कर्तरि। दिलीपः पर्वतस्य सौन्दर्यं पश्यन् आसीत्। कर्तरि महोदय। तत्र पश्यन् कः प्रत्ययः? शत्रुकृदन्त। शत्रु प्रत्ययः। अत्र अस्माकम् उच्चारणं सम्यक् भवेत्। शत्रु भिन्नं शत्रु भिन्नं। अत्र शत्रु प्रत्ययः। तदा एकः सिंहः नन्दिनीं बलात्कारेण गृहीतवान्। कर्तरि। कर्तरि। इदानीं सम्यक् शृण्वन्तु। अहं पूर्णं वाक्यं न वदामि। वाक्यस्य अर्धभागमेव अहं वदामि। तेन पीडिता धेनुः। कर्मणि। अधुना वाक्यस्य अवशिष्टं भागं पठामि। धेनुः उच्चैः क्रन्दनं कृतवती। कर्तरि। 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 एतादृशानि वाक्यानि अपि भवन्ति। तर्हि कश्चन भागः तत्र वाक्यं किम् अस्ति? धेनुः उच्चैः क्रन्दनं कृतवती इत्येव वाक्यं। तत्र कथं भूता धेनुः? अहं किं प्रश्नं पृष्टवान् अधुना? कथं भूता धेनुः? पीडिता धेनुः। कथं भूता धेनुः नाम पीडिता धेनुः। पुनः तत्र प्रश्नः भवति, केन पीडिता? तेन पीडिता धेनुः उच्चैः क्रन्दनं कृतवती। भवन्तः सम्यक् तत्र लक्षणं कुर्वन्ति इत्येव मम आनन्दः। नृपः आक्रन्दनं श्रुतवान्। कर्तरि। अपश्यत्। धेनुम् अपश्यत्। कर्तरि महोदय। कर्तरि। तत्र कर्तृपदं किम् अस्ति? सिंहः धेनुम् अपश्यति। सर्वदा प्रतिवाक्यं नृपः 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 इति लेखनीयं नास्ति। अध्याहारः अवगम्यते, प्रसंगानुरोधेन अवगम्यते। धेनुः धेनुं सिंहः आकर्षति। कर्तरि महोदय। सिंहः कर्तृ धेनुं कर्मपद। कर्मपदम्। इदानीम् आकर्षति इति क्रियापदस्य कः अर्थः? चलता। आकर्षति। कन्नड भाषायाम् आकर्षणम् इत्यस्य कः अर्थः? आकर्षितु। आकर्षितु। अट्राक्षन् इति अर्थः किल? आं महोदय। तत्तु कन्नड भाषया। संस्कृतभाषयापि मूलार्थः भिन्नः। आकर्षकम् इत्यपि अस्ति, किन्तु आकर्षति इत्यस्य साक्षात् पदस्य अर्थः अस्ति टु पुल्। टु पुल् इति अर्थः। तर्हि टु पुल् अट्राक्षन् अनयोः मध्ये सम्बन्धः अस्ति वा? सम्बन्धः अस्ति। आकर्षणं
अस्माकं शरीरं न, किन्तु अस्माकं मनः आकर्षणं, मनः आकर्षति। To pull our mind towards the object इति आकर्षति। तत्र वस्तूनि, आपणे वस्तूनि मम मनः आकर्षन्ति। आपणे वस्तूनि आकर्षकाणि सन्ति, किन्तु अत्र अर्थः टु पुल् इत्येव अर्थः, किन्तु अट्राक्षन् इत्यत्र कः अर्थः? टु पुल् द मैण्ड् अट्राक्षन् भवति। स्पष्टं वा? अहं किं वदन् अस्मि तत् स्पष्टं वा? अन्यत् एकवारं इदानीं सिंहः धेनुम् आकर्षति इत्यस्य कः अर्थः? लयन् इस् pulling the cow towards itself इति अर्थः। अथवा बालः क्रीडनकम् आकर्षति। बालः क्रीडनम् आकर्षति इत्यस्य अहं चित्रणं करोमि। अत्र कार्वाहनम् अस्ति, कार्वाहनम् अस्ति इति भवन्तः चिन्तयन्तु। अस्तु वा? इदानीं कदाचित् क्रीडनकेषु एतादृशी रज्जु भवति। पुनः बालकः किं करोति? बालकः एतां रज्जुं गृहीत्वा अग्रे गच्छति। तर्हि बालकः किं करोति? बालकः वाहनम् आकर्षति। स्पष्टं वा? आम् महोदय। दृष्टं किल एतादृशं? बालकाः क्रीडन्ति किल, शिशवः, बालाः, बालिकाः क्रीडन्ति। रज्जु भवति, रज्जु नाम रोप्, रज्जु भवति। एतादृशानि क्रीडनकानि भवन्ति। तर्हि अत्र बालकः किं करोति? क्रीडनकं, वाहनं, यानं बालकः आकर्षति इति क्रियापदम्। किन्तु आकर्षति इति क्रियापदस्य अपरः अपि प्रयोगः अस्ति। तस्य अपि चित्रणं करोमि। इदानीम् अत्र किम् अस्ति? एका उत्पीठिका अस्ति। अत्र कश्चन विक्रयकः अस्ति। सः अत्र बैनर् स्थापितवान्। किम् इति? ऐस् क्रीम् इति। एतत् दृष्ट्वा बालकस्य आकर्षणं भवति। अत्र आकर्षणम् इत्यस्य कः अर्थः? पुल् एव अर्थः, किन्तु कस्य पदार्थस्य पुल्? बालकस्य मनसः पुल् भवति। मनसः अथवा मनसस्य बालकस्य मनसस्य आकर्षणं भवति। अत्रापि पुल् एव। अत्र आगच्छतु इति ऐस् क्रीम् वदति। अतः बालः तत्र गन्तुम् इच्छति, खादितुम् इच्छति। महोदय, मनसा नपुंसकलिङ्ग? पदद्वयम् अस्ति। मनस् शब्दः सकारान्तः नपुंसकलिङ्गम्, अथवा मनस शब्दः अकारान्तः पुल्लिङ्गम्। अर्थः समानः, किन्तु मनस् शब्दः अपि अस्ति। मनस् अस्ति चेत् षष्ठी विभक्ति रूपं भवति मनसः। मनस शब्दः अस्ति चेत् षष्ठी विभक्ति रूपं भवति मनसस्य, रामः रामस्य।
मनसः मनसा अल मनसः मनसौ मनसाः प्रथमे हा, भक्ति महोदय। सत्यं मनसः मनसौ मनसाः इति अस्य अस्य मनः मनसि मनांसि मनांसि भवति। अत्र मनसः मनसौ मनसाः रामशब्दवत् रामवत्। अस्तु कथां प्रति गच्छामः। दिलीपः कुपितः अभवत् कर्तरि वा कर्मणि वा? कर्तरि। किन्तु तत्र प्रत्ययः कः? कुपितः ता प्रत्यय महोदय। त प्रत्यय अस्ति चेत् कर्तरि भवति वा कर्मणि भवति वा? कर्मणि। अमान्यतया कर्मणि किन्तु कर्तरि अपि सर्वेषां धातूनां क्त प्रत्ययान्तरूपाणां कर्तरि न भवति, केषाञ्चन एव। महोदय ता प्रत्ययಕ್ಕೆ तावತ್ತು प्रत्यय अल कर्तरि अल्ल। आं सत्यं, किन्तु क्त प्रत्ययः उत्सर्गरूपेण कर्मणि अपवादः एक्सेप्शन् अपवादः कर्तरि अपि भवति। इदानीम् अत्र वाक्यं किम् अस्ति? दिलीपः अभवत्। अभवत् इति लट् लकारः लङ् लकारः कर्तरि अस्ति वा कर्मणि अस्ति वा? कर्तरि। कर्तरि अस्ति। कुपितः इति तत्र विशेषणं पदं कस्य? दिलीपस्य। दिलीपः कुपितः अभवत्। यदि कर्मणि अस्ति तर्हि अभवत् इति न भवेत् किल? अथवा दिलीपः अभवत् इति न भवेत्, दिलीपेन इति भवेत्। किन्तु दिलीपेन इति नास्ति, दिलीपः कुपितः अभवत्। अतः अत्र एक्सेप्शन् रूपेण कुपितः इति पदस्य कर्तरि अपि प्रयोगः भवति, कर्मणि एव इति न। तर्हि एतादृशाः अन्ये धातवः सन्ति वा? गतः अपि कर्मणि अपि भवति कर्तरि अपि भवति। रामेण वनं गतम्, रामेण वनं गतम्, अथवा रामः वनं गतः। उभय, अत्र कर्तरि अत्र कर्मणि, किन्तु प्रत्ययः तु क्त इत्येव अस्ति। केवलम् एतादृशम् अपि भवति इति भवतां ज्ञानं भवतु, भवतां परिचयः भवतु यत् अस्तु क्त प्रत्ययस्य प्रयोगः कर्तरि अपि भवति इति नूतनः विषयः भवन्तः जानन्तु। महोदय ಅಲ್ಲಿ ದಿಲೀಪः ಬಂದ ಕಾರಣ ಕುಪಿತः पुल्लिङ्ग ಬಂದದ? आं सत्यं। यदि दिलीपः नास्ति, दिलीपस्य पत्नी अस्ति तर्हि कुपिता इति भवेत्। दिलीपस्य पत्नी कुपिता अभवत्। ಕರ್ತರಿಗೆ ಅನುಗುಣವಾಗಿ ಬರುದು ಕರ್ತರಿ ಪ್ರಯೋಗದಲ್ಲಿ ತಾ ಪ್ರತ್ಯಯ। कर्तरि क्त प्रत्ययस्य कर्तरि अपि भवति, किन्तु सर्वेषां धातूनां न, केषाञ्चन धातूनामेव। इदानीं प्रश्नः भवति केषां धातूनाम् इति। तत्र आवलिः इति नास्ति, एवमेव अभ्यासेन ज्ञायते। सिंहस्य वधं कर्तुं निश्चयं कृतवान्। कर्तरि वा कर्मणि वा? कर्तरि। कर्तरि। निषङ्गात् बाणं स्वीकर्तुं करं स्थापितवान्। कर्तरि। किन्तु करः तत्र एव स्थगितः अभवत्। स्थगितः ता प्रत्यय। सत्यं, किन्तु वाक्यं कर्तरि प्रयोग। अत्र वाक्ये कथं ज्ञातव्यं? वाक्ये कर्तृपदं किम् अस्ति? करः। अभवत् तद् भवतु, कर्तृपदं करः अस्ति।
करः इति पदस्य विभक्तिः का? प्रथमा विभक्तिः एकवचनम्। इदानीं कर्तृपदं प्रथमा विभक्तौ अस्ति चेत् कर्तरिप्रयोगः, कर्तृपदं तृतीया विभक्तौ अस्ति चेत् कर्मणि प्रयोगः। कर्मणि। एवं ज्ञातव्यम्, एवं परिशीलनं परीक्षणं कर्तव्यम्। ಅಲ್ಲ ಮಹೋದಯ, ಆಗ ಕ್ರಿಯಾಪದವು ಚೇಂಜ್ ಆಗ್ತದಲ್ಲ ಮಹೋದಯ? ಕ್ರಿಯಾಪದವನ್ನು ನೋಡಿ ಕರ್ತರಿ ಕರ್ಮಣಿ ಗ್ರಹಿಸ್ಲಿಕ್ಕೆ ಆಗುದಿಲ್ವಾ? कदाचित् न, अतः अहम् उपायान्तरं वदामि। कर्तृपदस्य परीक्षणं कुर्वन्तु। कर्तृपदस्य का विभक्तिः तत्र तद्विषयम् आदौ जानन्तु, तदा स्पष्टः भवति। नृपस्य अपमाननं सञ्जातम्, कर्मणि। कर्मणि तावत्। कोपः अपि अधिकः जातः, ಕರ್ತರಿ ಮಹೋದಯ। इदानीं कर्तृपदं किम् अस्ति अस्मिन् वाक्ये? कोपः। कस्य कस्य कोपः अधिकः जातः? दिलीपस्य। दिलीपस्य कोपः अधिकः जातः। यथा प्राक्तनं वाक्यं नृपस्य अपमाननं सञ्जातं, कोपस्य दिलीपस्य कोपः अपि अधिकः जातः। वाक्यद्वयमपि कर्मणि अस्ति। कदाचित् कदाचित् अत्र स्पष्टं लिखामि एकवारं। कदाचित् कर्तृपदं कर्तरि क्षम्यताम्, अहम् उपरि स्पष्टं लिखामि। कर्तृपदं कर्तरि प्रथमा एव विभक्ति। कर्मणि का विभक्तिः? तृतीया। तृतीय विभक्ति। कदाचित् षष्ठी अपि। तर्हि अत्र उदाहरणे कर्तृपदस्य का विभक्तिः? षष्ठी। नृपस्य अपमाननं सञ्जातं, नृपस्य कोपः अपि अधिकः जातः। अस्तु वा? आं महोदय। इदानीम् अग्रे किञ्चित् पठतु। अहं मन्दं मन्दं बोधयामि, यतोहि आरम्भस्तरः सम्यक् अस्माकम् अवगमनं भवतु। अनन्तरं किञ्चित् वेगेन गच्छामः। शरत् महोदय अग्रे पठतु। तदा नृपम् उद्दिश्य सिंहः, भूपाल क्षमः मास्तु, तव सर्वम् अस्त्रं शस्त्रं च व्यर्थं भवति। अहं शिवस्य सेवकः, मम नामधेयं कुम्भोदरः इति। समीपे देवदारुवृक्षं पश्यसि खलु? पार्वती प्रीतिपूर्वकं तं वृक्षं वर्धितवती। वृक्षस्य रक्षणार्थं पार्वती मां नियुक्तवती। अत्र आगतः प्राणी मम आहारः, अतः धेनुं न त्यजामि इति अकथयत्। अग्रे अपि पठतु, पूरयतु, कथां पूरयतु। तत् वचनं श्रुत्वा नृपः, अहम् अपि शिवपूजकः, शिवः गौरवार्हः, मम आचार्यः वसिष्ठः, तस्य धेनुः एव धनम्, अतः प्रार्थनां करोमि, मम देहं खाद, धेनुं त्यज इति अवदत्। सिंहः किञ्चित्
अहसत् अहसत् त्वं जगत्प्रभुः नूतनं वयः सुन्दरं शरीरम् इदं सर्वम् अल्पस्य कारणेन त्यजसि किं त्वं विचारमूढः इति अकथयत्। एकवारं पश्यन्तु। तत्र पदस्य अर्थः अस्पष्टः अस्ति चेत् मां पृच्छतु अधुना। सर्वाणि पदानि सरलानि एव सन्ति। पुनः तत्र ग्रन्थे एव कथायाः अर्थः अपि कन्नडभाषया वा आङ्ग्लभाषया वा लिखितः अस्ति। तदपि एकवारं पठन्तु। पुनः कथायाः अनन्तरं तत्र केचन प्रश्नाः सन्ति। एतेषाम् उत्तरं लिखत। धेनुः किमर्थं क्रन्दनं कृतवती? नृपस्य अपमानं किमर्थं सञ्जातं? कुम्भोदरः कस्य रक्षणं करोति? कुम्भोदरस्य आहारः कः? आचार्यस्य वसिष्ठस्य धनं किम्? इति अत्र कति पञ्चप्रश्नाः सन्ति। इदमेव भवताम् अभ्यासकार्यम्। एतेषां पञ्चानां प्रश्नानाम् उत्तराणि लिखित्वा मह्यं प्रेषयन्तु। पुनः अस्माकम् अग्रिमः पाठः यदा भविष्यति तदा चर्चां करिष्यामः। अत्रैव पाठस्य समाप्तिः भवति। अपरः कोऽपि प्रश्नः नास्ति इति अहं चिन्तयामि। तर्हि पाठस्य समाप्तिं करोमि वा? अस्तु, तर्हि मङ्गलश्लोकं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।